नमस्कार। मैं संहिता जोशी रानड़े, संस्कृत विषय की छात्रा। मैं डेक्कन कॉलेज में संस्कृत विषय पर संशोधन कर रही हूँ। आज 12 जनवरी स्वामी विवेकानंद जी का जन्मदिवस। स्वामी विवेकानंद जी का यह जन्मदिवस आज पूरे देश में राष्ट्रीय युवा दिन के तौर पर मनाया जाता है। स्वामी जी का चरित्र, उनका व्यक्तित्व तथा उनके विचार का प्रभाव पूरे विश्व में अभूतपूर्व रहा है। उन्हीं के चरित्र का, उनके वैशिष्ट्य का, उन्होंने सारे देशवासियों के सामने रखे हुए ध्येय का हम आज पुनस्मरण करने वाले हैं। राष्ट्रीय युवा दिवस तथा स्वामी विवेकानंद जी का जन्म दिवस, इन दोनों अवसरों को लेकर आज हम एक विशेष साक्षात्कार करने वाले हैं। इस साक्षात्कार के लिए हमारे सविध उपस्थित हैं श्री शिरीष जी भेड़सगांवकर महोदय। नमस्कार। नमो नमः सर्वेभ्यः। अहं संहिता जोशी रानडे, संस्कृतस्य छात्रा। अहमत्र डेक्कन् महाविद्यालये संस्कृतस्य संशोधकरूपेण कार्यं करोमि। अद्य 12 जनवरी। अद्य जनवरी मासस्य 12 दिनाङ्कः। स्वामी विवेकानन्दानां जन्मदिवसः। अयं जन्मदिवसः सम्पूर्णे भारतदेशे राष्ट्रीययुवादिनरूपेण समाचर्यते। स्वामी विवेकानन्दानां व्यक्तित्वं, तेषां चरित्रं तथा तेषां विचाराणां प्रभावः सम्पूर्णे विश्वे अभूतपूर्वः आसीत् इति सर्वप्रसिद्धमेव। स्वामी विवेकानन्दानां जन्मदिनं तथा राष्ट्रीययुवादिनम् इति उभयोः अवसरयोः समाचरणाय अद्य अस्माभिः आयोजितः एकः साक्षात्कारः। अस्मिन् साक्षात्कारे अस्माभिः सह वर्तन्ते मान्याः श्री शिरीष जी भेड़सगांवकर महोदयः। नमस्कार। श्री शिरीष जी महोदय संस्कृत भारती के अखिल भारतीय प्रचार प्रमुख हैं। उन्होंने अपना पूर्ण जीवन वह संस्कृत भारती में वह संस्कृत प्रचार का कार्य पूर्णकालिक रूप में आज कर रहे हैं। स्वामी विवेकानंद जी के चरित्र से प्रेरित श्री शिरीष जी आज हमारे सविध है, आज हमारे साथ है। यह हमारे लिए सौभाग्य की बात है। भारतीय संस्कृति के लिए संस्कृत का प्रचार और प्रसार अतीव महत्वपूर्ण है। संस्कृत भारती संस्कृत के प्रचार और प्रसार के लिए कई वर्षों से कार्यरत है। 24 से ज़्यादा देशों में आज संस्कृत भारती की शाखाएं और उपक्रम चलते हैं। संस्कृत भारती आज पूरे विश्व में संस्कृत का प्रचार और प्रसार कार्य कर रही है। ऐसे संस्कृत भारती के अखिल भारतीय प्रचार प्रमुख श्री शिरीष जी भेड़सगांवकर आज हमारे साथ यहाँ उपस्थित हैं। संस्कृत भारत्याः सम्पूर्णे विश्वे विविधाः कार्यक्रमाः संस्कृतप्रचाराय संस्कृतप्रसाराय च प्रचलन्ति। संस्कृतभारत्याः अखिलभारतीयप्रचारप्रमुखरूपेण कार्यं कुर्वन्तः श्री शिरीष भेड़सगांवकर महोदयाः अस्मत्सविधे अद्य उपस्थिताः। सर्वप्रथमम् अहं तेषां स्वागतं व्याहरामि। महोदयः नमस्कार। अत्र प्रथमः प्रश्नः यत् मह्यं शतयुवाः ददातु, अहं विश्वं परिवर्तयामि। स्वामी विवेकानन्दानां युवकानां निर्माणशक्तेः उपरि महान् विश्वासः आसीत्। तथा च भारतदेशे यूनां संख्या अधिका। तस्याः राष्ट्रदृढीकरणाय समाजहिताय च महती उपयुक्तता इति तेषां मतमासीत्। स्वामिनां पुरतः यूनां कृते कश्चन विशिष्टं ध्येयमासीत्, विशिष्टं लक्ष्यमासीत्। तत् किम् इति विषये कृपया विवृणोतु। मुझे 100 युवक दो और मैं पूरे विश्व में परिवर्तन लाऊंगा। ऐसा स्वामी जी का विचार अतीव प्रसिद्ध है। स्वामी जी का युवा शक्ति के ऊपर महान विश्वास था। आज भारत में युवकों की संख्या अधिक है। उसका राष्ट्रहित के लिए, समाज को दृढ़ करने के लिए महान उपयोग हो सकता है, यह स्वामी जी का विचार था। स्वामी जी ने इसीलिए
आज के युवकों के सामने एक विशिष्ट ध्येय रखा है, एक विशिष्ट लक्ष्य रखा है। वह क्या लक्ष्य है, यह हमें कृपया बताएं। सत्यं स्वामी विवेकानन्दः यूनां कृते ऐडाल् अस्ति, आदर्शपुरुषः अस्ति। यदा भारते सर्वे जनाः निराशाः आसन्, भारतराष्ट्रं दासानुदासं जातम् आसीत्, आङ्ग्लजनानां राज्यम् अत्र आसीत्। तदा स्वामी विवेकानन्दः यूनां मनसि प्रेरणां जागरितवान्। सः ऊर्जायाः प्रेरणास्रोतः। सः वदति, स्टैंड अप, बी बोल्ड, बी स्ट्रांग, टेक द होल रिस्पांसिबिलिटी ऑन योर शोल्डर्स एंड नो दैट यू आर द क्रिएटर ऑफ योर ओन डेस्टिनी। उत्तिष्ठत, जाग्रत, प्राप्यवरान् निबोधत। एतादृशानि स्वामी विवेकानन्दानां वचनानि यूनां प्रेरकानि सन्ति। तेन कारणेन युवकाः प्रेरिताः। वयं सर्वे जानीमः यत् विवेकानन्दस्य कालात् एव भारतस्य नवोत्थानम् आरब्धम्। इंडियन रिनेसेन्स्, तस्य प्रारम्भः एव विवेकानन्दः। अतः एव वयं जानीमः यत् अनन्तरं नैके युवकाः स्वातन्त्र्य आन्दोलने कुर्तितवन्तः। महात्मा गान्धी भवतु, पंडित जवाहरलाल नेहरू, नेताजी सुभाष चंद्र बोस, नैके क्रान्तिकारकाः, एते सर्वे वदन्ति यत् विवेकानन्दस्य ग्रन्थान् पठित्वा, तस्य भाषणानि पठित्वा वयं प्रेरणां प्राप्स्यामः। यथा फ्रेंच तत्त्वज्ञः रोमा रोला वदति यत् विवेकानन्दस्य भाषणानि पठित्वा मम शरीरे विद्युत् सञ्चारः भवति। ये तस्य भाषणं श्रुतवन्तः तेषां किं जातं स्यात्। शिकागो परिषदि विवेकानन्दस्य भाषणं तु वयं जानीमः एव। तस्य केवलम् उद्बोधनं लेडीस् एण्ड् जेण्टल्मन् इति न सः उक्तवान्। सः उक्तवान्, मै सिस्टर्स् एण्ड् ब्रदर्स् आफ् अमेरिका। केवलं तस्य एतत् सम्बोधनं श्रुत्वा एव जनानां मनसि महान् ऊर्जायाः सञ्चारः जातः। एतादृशी तस्य वाणी आसीत्। अतः सः यूनां कृते अतीव प्रेरकः। यूनां पुरतः तेन यत् ध्येयं स्थापितं, यत् अस्माकं राष्ट्रं वयं पुनः भारतस्य विश्वस्य गुरुपदे स्थापयामः, भारतं पुनः सर्वश्रेष्ठं करिष्यामः, एतादृशम् उदात्तम् उन्नतं ध्येयं यूनां पुरतः संस्थाप्य सः सर्वान् यूनः प्रेरयति। एतादृशः स्वामी विवेकानन्दः वस्तुतः यूनां कृते आदर्शः, यूनाम् ऐडाल् अस्ति। अतः अद्य युवादिनम् इति सार्थकमेव। योग्योक्तं भवता, अतीव योग्यं। स्वामी विवेकानन्दानां चरित्रं सर्वेष्वपि अतुलम् उत्साहं निर्माति। तत् सर्वदा प्रेरकमेव। तेषां व्यक्तित्वं मोहकं तथा च तेषां विचाराः अपि मोहकाः। तस्य किं कारणं? तस्य महत्त्वपूर्णं कारणं यत् तेषां चारित्र्यम् अतुलमासीत्। तस्य विशिष्टानि लक्षणानि आसन्। तानि कानि? तेषां के महत्त्वपूर्णाः चरित्रगुणाः? तद्विषये वयं ज्ञातुमिच्छामः। विवेकानन्दस्वामिनः व्यक्तित्वे अतीव महत्त्वपूर्णः यः तस्य गुणः, सः आसीत् सर्वेषां भारतीयानां विषये अत्यन्तिकस्नेहभावः, अत्यन्तिकी आत्मीयता। सः यदा शिकागो नगरे तस्य सर्वधर्मपरिषदि भाषणम् अभवत्, तस्मिन् दिवसे यः प्रसङ्गः जातः, तं प्रसङ्गम् अत्र अतीव उत्तमः अस्ति। तस्य स्वामी विवेकानंद जी के जीवन का, व्यक्तिमत्व का निदर्शक कौन सा क्या हो सकता है, ऐसा वो उनके जीवन का प्रसंग है। जब वो भाषण हो गया और सारे लोग उठकर तालियां बजाने लगे, स्वामी जी बड़े विख्यात हो गए
और उस दिन हमको मालूम है कि सुबह सुबह जो स्वामी जी वहाँ हाथ फैलाए हुए लोगों को याचना करते हुए रास्ते से जा रहे थे, लेकिन किसी ने उनको आश्रय नहीं दिया। ऐसे अनामिक अवस्था में जा रहे ये युवा सन्यासी, परंतु वो श्रांत होकर एक रास्ते में एक जगह बैठ गए। सः तत्र उपविष्टः आसीत् मार्गे एव। तदा एव पुरतः द्वारम् उद्घाटितं। तस्मात् द्वारात् एका भगिनी आगता, जॉर्ज डब्ल्यू हेल्। तस्याः गृहे सा विवेकानन्दं स्वगृहं नीतवती। अनन्तरं तस्याः साहाय्येन एव सा परिषदि प्रवेशं प्राप्तवान्। यदा तस्य भाषणं जातं सर्वे रोमाञ्चिताः। स्वामीजी तस्याः गृहम् आगतवान्। रात्रौ तस्याः गृहे एव सः न्यवसत्। रात्रौ मध्यरात्रौ एषा हेल् भगिनी विवेकानन्दस्य प्रकोष्ठात् रुदनध्वनिं श्रुतवती। रुदनध्वनि कः रोदिति, किमर्थम् एषा महोदया रोदिति? सा प्रकोष्ठस्य समीपं गत्वा श्रुतवती। स्वामीजी किञ्चित् अन्तः सा दृष्टवती। तदा सा ज्ञातवती यत् स्वामीजी मञ्चके शयानः न आसीत्, सा अधः उपविश्य रुदन् आसीत्। परन्तु तस्मिन् क्षणे सा तं न पीडितवती, तं न मध्ये विक्षेपं न कृतवती। द्वितीयदिने अल्पाहारसमये सा स्वामिनं पृष्टवती, महोदय रात्रौ किमर्थं रोदन् आसीत्? तदा स्वामीजी उक्तवान्, अहं मम भारतं स्मृतवान्। भारते मम बान्धवाः कीदृशाम् अवस्थायां निवसन्ति, तेषाम् अवस्थां दृष्ट्वा मम मनसि दुःखावेगः आगता। भारत के अपने भाई जिस प्रकार रह रहे हैं, हम जानते हैं कि रामकृष्ण परमहंस जी के निर्वाण के बाद स्वामी जी 6 वर्ष भारत में घूमे हैं, गांव गांव गए हैं, पैदल गए हैं, पूरे भारत की परिक्रमा उन्होंने की है। और उस परिक्रमा के काल में जो भारतीय जनजीवन का दर्शन उनको हुआ, उसका उनको स्मरण आ रहा था। वो बोलते हैं कि मेरे देश बांधव जिस अवस्था में रह रहे हैं, उनकी दुरवस्था, उनकी दरिद्रता, उनकी अज्ञानग्रस्तता देखकर मैं सह नहीं पा रहा हूँ। यहाँ का वैभव और मेरे भाइयों की, मेरे देश बांधवों की स्थिति, इसकी तुलना जब मैं करता हूँ तो मेरे मन में ये दुखावेग आ गया। अतः अहम रुदन आसम। स्वामी जी स्वामिनः नेत्रयोः ये अश्रुपातः अश्रवः तत्र पतितः अहं मन्ये तेन एषा भूमि कंपिता। स्वामी जी महोदयस्य वचनानि तस्य अन्तःकरणात् आगच्छन्ति, तस्य हृदयात् आगच्छन्ति। अतः तत्र महती शक्ति वर्तते। स्वामिनः एतादृशः अन्तःकरणे भारतीयानां सर्वेषां विषये यः भावः, अहं मन्ये तस्य व्यक्तित्वस्य सः एव महत्त्वपूर्णः अंशः। अतः अनन्तरम् अपि यदा सः भारतम् आगतवान्, सम्पूर्णदेशे सः तु विख्यातः जातः आसीत्। अतः तं द्रष्टुं शतशः सहस्रशः युवकाः आगच्छन्ति स्म। तान् सर्वान् सः एतदेव बोधितवान् यत् भवन्तः अधुना उत्तिष्ठत, जाग्रत, प्राप्य वरान् निबोधत। अतः विवेकानन्दस्वामिनः भारतीयानां विषये अत्यन्तिकः स्नेहभावः एव तस्य चरित्रस्य अतीव महत्त्वपूर्णः। बहुत ही विश्लेषण आपने ये बहुत ही अच्छा विश्लेषण आपने ये किया। वयं सर्वे जानीमः यत् अस्माकं भारतीयसंस्कृतिः अतीव प्राचीना, अतीव पुराणी, तथापि तरङ्गिणी वत्सा सर्वेषामपि नूतनविचाराणां समन्वयं करोति। तथैव स्वामी विवेकानन्दानामपि विचाराः, स्वामी विवेकानन्दानामपि व्यक्तित्वम् अतीव तर्कशुद्धः, अतीव आधुनिकः विचारः। तथापि तेषां सर्वेषामपि विचाराणां मूलं नाम, तथापि तस्य सर्वस्यपि विचारस्य मूलमस्ति वेदगतं तथा च भारतीयसंस्कृतिनिष्ठं।
स्वामी जी के सारे विचार वेदों में और भारतीय संस्कृति में स्थित है, तथापि उनका पूरा व्यक्तित्व आधुनिक है, तर्कनिष्ठित है। एतादृशस्य चरित्रस्य कः विचारः भवतां कृते प्रेरकः अथवा भवतां प्रियः? एतत् सत्यं यत् सः केवलं परम्परावादी नास्ति। सः एवं वदति यत् सर्व् मैन् सर्व् गाड्। सः केवलं बोधिनिष्ठः नास्ति। भारतस्य स्थितिं दृष्ट्वा, भारतीयजनानां स्थितिं दृष्ट्वा सः यूनः प्रेरयति यत् वयं भारतीयानां सेवां कुर्मः, अस्माकं बान्धवानां सेवां कुर्मः। सः प्रथमः एव सन्यासी यः स्वशिष्यान्, स्वगुरुबन्धून्, तदा राजस्थाने अकालः जातः। अकाले जनानां महती पीडा आसीत्। अतः सेवाकार्यार्थं सः स्वगुरुबन्धून्, शिष्यान् अपि प्रेषितवान्। अपने गुरुबंधु भाइयों को उन्होंने राजस्थान में हुए अकाल के लिए लोगों की सेवा करने के लिए भेजा था। ये विवेकानंद जी का एक विशेष गुण है। वो उनके जो विचार हैं वो भारतीयों के उत्थान के विचार है। भारतीयों में वो प्रेरणा जगाते हैं और इसीलिए वो विज्ञान और अध्यात्म द्वयोः संयोजनं करोति। सः पूर्व तथा पश्चिम द्वयोः संस्कृत्योः अपि संयोजनं करोति। सः वदति यत् वयं सर्वे अस्माकम् आध्यात्मिकं तथा विज्ञानं द्वयोः संयोजनेन वयं भारतस्य उत्थानं कुर्मः। अतः सः भौतिक उत्कर्षं, समुत्कर्षं तथा निःश्रेयसं द्वयोः अपि संयोजनं सः इच्छति स्म। अतः सः तथैव प्रेरयति। यथा सः वेदा प्रेरणां प्राप्नोति तथैव गौतमबुद्धात् अपि सः प्रेरणां प्राप्नोति। वयं सर्वे जानीमः भगिनी निवेदिता तस्य प्रमुखः शिष्यः। यदा भगिनी निवेदितां सः दीक्षां दत्तवान् तदा गौतमबुद्धस्य प्रतिमायाः पुरतः सः तस्यै सः दीक्षां दत्तवान्। सः उक्तवान् गौतमबुद्धस्य करुणा तथा आद्य शंकराचार्याणां ज्ञानं द्वयोः संयोजनम् अद्य भारतस्य कृते आवश्यकम्। अनन्तरं सः भगिनी निवेदिताम् उक्तवान् यदि भवती मम शिष्या भवितुम् इच्छति तर्हि भवत्या भारतीयस्त्रीणां सेवा करणीया भवेत्, तासां कृते कार्यं करणीयं भवेत्। अनन्तरं वयं सर्वे जानीमः यत् भगिनी निवेदिता बालिकानां कृते एकां शालां कलकत्तानगरे आरब्धवती। एवं विवेकानन्दस्य विचारे एषा या भावः अस्ति यत् वयं सर्व् मैन् सर्व् गाड्, दरिद्रनारायणः दरिद्रदेवो भव, एतादृशं सः वचनं वदति। अतः एषः विचारः विवेकानन्दस्य विचाराणाम् अतीव महत्त्वपूर्णः विचारः इति अहं। सत्यं, सः विचारः सर्वत्र अपि अस्माकं भारतीयसंस्कृतौ वर्तते एव। यतोहि तत्र सेवाभावः अथवा सेवाकार्यम् संस्कृतिं वयं द्रष्टुं शक्नुमः। सः सेवाभावः अस्माकं संस्कृतेः व्यवच्छिन्नं लक्षणम् इति अहं मन्ये। भारतीयसंस्कृतेः समग्राध्ययनाय संस्कृतस्य आवश्यकता तु अस्ति एव। वयं सर्वे इदमपि जानीमः यत् स्वामी विवेकानन्दाः बहुत्र संस्कृतस्य अध्ययनं कृतवन्तः। बहुत्र तैः वेदान्तग्रन्थानां, व्याकरणग्रन्थानां, वेदानां च अध्ययनं कृतं। तेनैव तेषां भारतीयसंस्कृतौ विचारः अधिकः दृढः अभवत्। तस्य संस्कृतविषयकः रुचिः, तेषां संस्कृतविषयकः विचाराः के आसन् इति वयं ज्ञातुमिच्छामः। संस्कृतविषये विवेकानन्दस्वामिनः आग्रहः आसीत्। सः विदेशे अधिकानि अधिकानि कृतवान्, अतः आङ्ग्लभाषया कृतवान्, तत्तु सत्यमेव तेषां ज्ञानार्थं। परन्तु ततः अमेरिकातः स्वगुरुबन्धून् यदा सः पत्रं लिखति तत्र पत्रे भवन्तः संस्कृतं पठन्तु इति सः लिखति। तस्य कानिचित् संस्कृतपत्राणि अपि उपलब्धानि सन्ति। यदा सः भारते प्रवासे आसीत्
तदा एव सः संस्कृतं पठितवान्। प्रवासे बडोदानगरे पठितवान्, अत्र पुणेनगरे अपि सः संस्कृतस्य अध्ययनं कृतवान्। एवं स्थाने स्थाने सः संस्कृतस्य अध्ययनं कृतवान्। परन्तु तस्य संस्कृतविषये तस्य मनसि या आसक्तिः आसीत्, तद्विषये तस्य जीवनस्य अन्तिमं दिनं यदि वयं पश्यामः तर्हि वयं सम्यक् अवगन्तुं शक्नुमः। उनके जीवन का जो अंतिम दिन है 4 जुलाई 1902, उस दिन वो बेलूर मठ में थे। उनको मालूम था कि आज मेरे जीवन का अंतिम दिन है, क्योंकि दिनदर्शिका में उस दिन पर उन्होंने चिन्हांकित किया था। उन्होंने पहले किसी को बोला नहीं था, लेकिन बाद में लोगों के ध्यान में आया कि उस दिन को उन्होंने चिन्हांकित किया था। वो उनके जीवन का अंतिम दिन था। उनके अंतिम दिन की दिनचर्या यदि हम देखेंगे तो हमारे ध्यान में आएगा कि पूरे दिन में उन्होंने एक ही काम किया है, एकमेव कार्यं सः कृतवान्। सर्व मठवासिनः ये आसन् तान् सर्वान् सः प्रातः एव आहूतवान्। तान् सर्वान् सः संस्कृतं पाठितवान्। घण्टात्रयं सः संस्कृतं पाठितवान्। अनन्तरं तस्य कश्चन शिष्यः तेन सह किञ्चित् विहारार्थं सः गतवान्। तदा विहारसमये तं शिष्यं सः उक्तवान्, मम जीवनस्य एकं कार्यं केवलम् अवशिष्टमस्ति। शिष्यः यदा पृष्टवान् किं तत् कार्यं, तदा स्वामीजी उक्तवान्, अहं कलकत्तानगरे एकं संस्कृतमहाविद्यालयम् आरब्धुम् इच्छामि, परन्तु तत् कार्यम् अवशिष्टम्। विहारं कृत्वा स्वमठम् आगतवान्, स्वप्रकोष्ठं गतवान्। अनन्तरं केनचित् कालेन एव तस्य देहः शान्तः जातः। कल्पयन्तु, यदि वयं जानीमः यत् अद्य मम जीवनस्य अन्तिमः दिवसः, तर्हि अहं किं करोमि? यदेव जीवनस्य अवशिष्टं अत्यन्तं महत्त्वपूर्णं कार्यं तदेव अहं करोमि। स्वामीजी सर्वान् संस्कृतं पाठितवान् तस्मिन् दिवसे, अतः संस्कृतं सर्वे पठेयुः, सर्वे भारतीयाः संस्कृतं पठेयुः इति तस्य इच्छा आसीदेव। संस्कृतविषये भिन्नभिन्नसमये सः उक्तवान् अस्ति एव यत् संस्कृतस्य वैभवं, संस्कृतज्ञानभाषा, संस्कृतम् अस्माकं भारतीयसंस्कृतेः भाषा, तत्र विज्ञानमपि अस्ति, अस्माकं ज्ञानविज्ञानपरम्परा सर्वा संस्कृतेन अस्ति इति भिन्नभिन्नसमये तेन उक्तम् अस्ति एव। परन्तु संस्कृतविषये कीदृशी आसक्तिः तस्य मनसि आसीत् इति वयं तस्य जीवनस्य अन्तिमप्रसङ्गेन ज्ञातुं शक्नुमः। अतः अहं मन्ये अद्य विवेकानन्दस्वामिनः जन्मदिनं, यदि वयं विवेकानन्दस्वामिनम् आदराञ्जलिम् अर्पयितुम् इच्छामः, विशेषतः सर्वे युवकाः, अद्य युवादिनमपि अस्ति, अतः सर्वे युवकाः विवेकानन्दस्वामिनं वयं सर्वे आदराञ्जलिं कथम् अर्पयामः? अहं मन्ये वयं संस्कृतपठनस्य आरम्भं कुर्मः, सरलतया संस्कृतं पठामः। संस्कृतभारती तदर्थं सिद्धा अस्ति। सर्वान् संस्कृतं पाठयितुं, सरलतया संस्कृतं पाठयितुं, सम्भाषणसंस्कृतं पाठयितुं भाषा अस्माकं मुखे भवेत्। भाषा तु मुखे भवति खलु, अतः भाषा अस्माकं मुखे भवेत्। सामान्यवार्तालापः अपि संस्कृतेन सहजतया सरलतया संस्कृतं पठितुं वयं पठामः। अहं मन्ये विवेकानन्दस्वामिनः तेन एव प्रसन्नः भवेत्। धन्यवादाः महोदयाः। संस्कृतिः संस्कृताश्रिता इति वचनं यथार्थमेव। स्वामी विवेकानन्दानां चरित्रे तस्य प्रत्ययः भवति। संस्कृति ही संस्कृताश्रिता, यह जो वचन है वो सच में यथार्थ है, क्योंकि स्वामी विवेकानंद जी के चरित्र में हमें उसका प्रत्यय मिलता है। स्वामी विवेकानंद जी के चरित्र के ऊपर जितनी चर्चा करें, जितना उनके विचारों का पुनस्मरण करें, उतना कम है, और वो हमेशा आनंददायी और प्रेरणादायी रहता है। आज जैसे महोदय ने कहा कि संस्कृत अध्ययन का प्रारंभ, यही अगर विचार आज हम लें और स्वामी विवेकानंद जी को वंदन करें, तो सच में उनके लिए यह वंदनांजलि होगी। स्वामी विवेकानन्दानां चरित्रस्य पुनस्मारणाय अस्माभिः एकः यदि विचारः अङ्गीक्रियते, सः विचारः नाम संस्कृताध्ययनं, तर्हि सा स्वामी विवेकानन्दानां कृते नूनं महान् वन्दनाञ्जलिः भवेत्। महोदयाः, भवान् अद्य अस्माकं कार्यक्रमे उपस्थिताः, तथा च अस्मान् योग्यं
स्वामी विवेकानन्दानां चरित्रविषये, तेषां ध्येयविषये, तेषां विचाराणां विषये मार्गदर्शनं कृतम्, उद्बोधनं कृतं। तस्य कृते वयं सर्वेपि अनुगृहीताः स्मः। नमस्कारः, धन्यवादः।